अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मदेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यं
अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्
रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्यकवचम् इन्द्रस्तृणु प्रवक्ष्यामि कवचं परमाद्भुतं यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्नभियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमः शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परिशिष्याय दत्त्वा मृत्युमवाप्नुयात् जगद्विलक्षणस्याय कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो दिनकरः स्वयं व्याधिप्रणाशि सौन्दर्ये विनियोगः प्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं सूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रः कपालं मे सदावतुः ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम् चक्षुर्मे पातु सूर्यश्च तारकं च विवर्तनः भास्करो मे धरं पातु दन्तान्दीनकरः सदा प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च महीरश्च सदा स्कन्धे जङ्घे पूषा सदावतु वक्षः पातु रविः सस्वन् नाभिं सूर्यः स्वयं सदा कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा वृन्धः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्ग पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरं जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभं पुरदत्तं च मनवे पुलस्येन तु पुष्करे मया दत्तं च तुभ्यं तस्मै कस्मै न देहि भो व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवान् रोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्षहविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचम् अज्ञात्वा यो मूढो भास्करं जयेत् 10 लक्ष प्रजप्तोऽपि मन्त्रसिद्धिर्न जायते। इति श्री ब्रह्मवैवर्तपुराणे बृहस्पतिकृत श्री सूर्यकवचम्। अथ श्री आदित्यकवचम्। श्री गणेशाय नमः। ॐ अस्य श्री आदित्यकवची स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदि छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम
यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मदेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण
ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ श्री सूर्यकवचम् इन्द्रस्तृणु प्रवक्ष्यामि कवचं परमाद्भुतं यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्नभियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमः
शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परिशिष्याय दत्त्वा मृत्युमवाप्नुयात् जगद्विलक्षणस्याय कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो दिनकरः स्वयं व्याधिप्रणाशि सौन्दर्ये विनियोगः प्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं सूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रः कपालं मे सदावतुः ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम् चक्षुर्मे पातु सूर्यश्च तारकं च विवर्तनः भास्करो मे धरं पातु दन्तान्दीनकरः सदा प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च महीरश्च सदा स्कन्धे जङ्घे पूषा सदावतु वक्षः पातु रविः सस्वन् नाभिं सूर्यः स्वयं सदा कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा वृन्धः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्ग पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरं जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभं पुरदत्तं च मनवे पुलस्येन तु पुष्करे मया दत्तं च तुभ्यं तस्मै कस्मै न देहि भो व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवान् रोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्षहविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचम् अज्ञात्वा यो मूढो भास्करं जयेत् 10 लक्ष प्रजप्तोऽपि मन्त्रसिद्धिर्न जायते। इति श्री ब्रह्मवैवर्तपुराणे बृहस्पतिकृत श्री सूर्यकवचम्। अथ श्री आदित्यकवचम्। श्री गणेशाय नमः। ॐ अस्य श्री आदित्यकवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः
जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मदेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः
रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ श्री सूर्यकवचम् इन्द्रस्तृणु प्रवक्ष्यामि कवचं परमाद्भुतं यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्नभियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमः शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परिशिष्याय दत्त्वा मृत्युमवाप्नुयात् जगद्विलक्षणस्याय कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो दिनकरः स्वयं व्याधिप्रणाशि सौन्दर्ये विनियोगः प्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं सूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रः कपालं मे सदावतुः ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम्
चक्षुर्मे पातु सूर्यश्च तारकं च विवर्तनः भास्करो मे धरं पातु दन्तान्दीनकरः सदा प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च महीरश्च सदा स्कन्धे जङ्घे पूषा सदावतु वक्षः पातु रविः सस्वन् नाभिं सूर्यः स्वयं सदा कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा वृन्धः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्ग पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरं जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभं पुरदत्तं च मनवे पुलस्त्येन तु पुष्करे मया दत्तं च तुभ्यं तस्मै कस्मै न देहि भो व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवान् रोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्षहविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचम् अज्ञात्वा यो मूढो भास्करं जयेत् 10 लक्ष प्रजप्तोऽपि मंत्रसिद्धिर्न जायते। इति श्री ब्रह्मवैवर्त पुराणे बृहस्पतिकृत श्री सूर्यकवचम्। अथ श्री आदित्य कवचम्। श्री गणेशाय नमः। ओम अस्य श्री आदित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदि छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं
सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मदेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे
भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामी कराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतम्। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री सूर्यकवचम्। इन्द्रस्तृणु प्रवक्ष्यामि कवचं परमाद्भुतं यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते। कवचं बिभ्रतो व्याधिर्नभियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमः। शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परिशिष्याय दत्त्वा मृत्युमवाप्नुयात्। जगद्विलक्षणस्याय कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो दिनकरः स्वयं। व्याधिप्रणाशि सौन्दर्ये विनियोगः प्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम्। ॐ क्लीं ह्रीं श्रीं सूर्याय स्वाहा मे पातु मस्तकम्। अष्टादशाक्षरो मन्त्रः कपालं मे सदावतुः। ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम्। चक्षुर्मे पातु सूर्यश्च तारकं च विवर्तनः। भास्करो मे धरं पातु दन्तान्दीनकरः सदा। प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च। महिरश्च सदा स्कन्धे जङ्घे पूषा सदावतु। वक्षः पातु रविः सस्वन् नाभिं सूर्यः स्वयं सदा। कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः। कर्णौ पातु सदा वृन्धः पातु पादौ प्रभाकरः। विभाकरो मे सर्वाङ्ग पातु सन्ततमीश्वरः। इति ते कथितं वत्स कवचं सुमनोहरं
जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभम् पुरदत्तं च मनवे पुलस्त्येन तु पुष्करे मया दत्तं च तुभ्यं तस्मै कस्मै न देहि भो व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवान् रोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्षहविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचम् अज्ञात्वा यो मूढो भास्करं जयेत् 10 लक्ष प्रजप्तोऽपि मंत्रसिद्धिर्न जायते। इति श्री ब्रह्मवैवर्त पुराणे बृहस्पतिकृत श्री सूर्यकवचम्। अथ श्री आदित्य कवचम्। श्री गणेशाय नमः। ओम अस्य श्री आदित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीगणेशाय नमः।
ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः आदित्यहृदयभूतो भगवान् ब्रह्मादेवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्ध्यौ सर्वत्र जयसिद्ध्यौ च विनियोगः। अथ स्तोत्र ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राम अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हेनः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान् हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च
यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्ता ततो गत्स्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान् आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत् अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ श्री सूर्यकवचम् इन्द्रस्तृणु प्रवक्ष्यामि कवचं परमाद्भुतं यद्धृत्वा मुनयः पूता जीवन्मुक्ताश्च भारते कवचं बिभ्रतो व्याधिर्नभियायाति सन्निधिं यथा दृष्ट्वा वैनतेयं पलायन्ते भुजङ्गमः शुद्धाय गुरुभक्ताय स्वशिष्याय प्रकाशयेत् खलाय परिशिष्याय दत्त्वा मृत्युमवाप्नुयात् जगद्विलक्षणस्याय कवचस्य प्रजापतिः ऋषिश्छन्दश्च गायत्री देवो दिनकरः स्वयं व्याधिप्रणाशि सौन्दर्ये विनियोगः प्रकीर्तितः सद्यो रोगहरं सारं सर्वपापप्रणाशनम् ॐ क्लीं ह्रीं श्रीं सूर्याय स्वाहा मे पातु मस्तकम् अष्टादशाक्षरो मन्त्रः कपालं मे सदावतुः ॐ ह्रीं ह्रीं श्रीं श्रीं सूर्याय स्वाहा मे पातु नासिकाम् चक्षुर्मे पातु सूर्यश्च तारकं च विवर्तनः भास्करो मे धरं पातु दन्तान्दीनकरः सदा प्रचण्डः पातु गण्डं मे मार्ताण्डः कर्णमेव च महीरश्च सदा स्कन्धे जङ्घे पूषा सदावतु वक्षः पातु रविः सस्वन् नाभिं सूर्यः स्वयं सदा कङ्कालं मे सदा पातु सर्वदेव नमस्कृतः कर्णौ पातु सदा वृन्धः पातु पादौ प्रभाकरः विभाकरो मे सर्वाङ्ग पातु सन्ततमीश्वरः इति ते कथितं वत्स कवचं सुमनोहरं जगद्विलक्षणं नाम त्रिजगत्सु सुदुर्लभं पुरदत्तं च मनवे पुलस्येन तु पुष्करे मया दत्तं च तुभ्यं तस्मै कस्मै न देहि भो व्याधितो मुच्यसे त्वं च कवचस्य प्रसादतः भवान् रोगी श्रीमांश्च भविष्यति न संशयः लक्षवर्षहविष्येण यत्फलं लभते नरः तत्फलं लभते नूनं कवचस्यास्य धारणात् इदं कवचम् अज्ञात्वा यो मूढो भास्करं जयेत् 10 लक्ष प्रजप्तोऽपि मन्त्रसिद्धिर्न जायते इति श्री
ब्रह्मवैवर्तपुराणे बृहस्पतिकृत श्रीसूर्यकवचम्।